श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपा तमहं वन्दे परमानन्दमाधवम्। नमः सर्वेभ्यः उपस्थितेभ्यः विद्वद्भ्यः। अस्यां संगोष्ठ्यां पूर्वोत्तर मीमांसा शास्त्रयोः ज्ञानोत्पत्ति प्रक्रिया इति विषयम् अधिकृत्य कांश्चन विचारान् अहम् अत्र उपस्थापयामि। वस्तुतः ज्ञानोत्पत्ति प्रक्रिया विषये वक्तव्याः अंशाः बहवः सन्ति। तथापि यथा समयम् अस्माभिः केचन विचाराः अत्र प्रस्तोतव्याः भवन्ति, ये प्रायेण तत्तद्दार्शनिकानाम् असाधारणा भवन्ति, तादृशाः विचाराः संगोष्ठ्याम् उपस्थापनीयाः। अतः एतदेव अहं मनसि कृत्य प्रारम्भे किञ्चित् सामान्य प्रक्रियां किञ्चिदिव अनूद्य ततः परम् असाधारण प्रक्रिया ज्ञानोत्पत्ति विषये का भवति पूर्वोत्तरमीमांसयोः इति इमं विषयं प्रस्तावयिष्यामि। अस्माभिर्ज्ञायते तर्कसङ्ग्रहादौ इदं प्रसिद्धमेव वर्तते। किं वर्तते? आत्मा मनसा संयुज्यते, मनः इन्द्रियेण, इन्द्रियम् अर्थेन, अर्थेन नाम विषयेण, ततः आत्मनि ज्ञानमुत्पद्यते। इदानीम् इन्द्रियस्य यः सम्बन्धः कथितः विषयेण सह, तस्य नाम भवति सन्निकर्षः इति। एवञ्च प्रत्यक्षस्थले इयं प्रक्रिया इन्द्रियसन्निकर्षेण ज्ञानम् उत्पद्यते इति। अयं विषयः सर्वैरपि स्वीकृतः अस्ति। चक्षुषा घटदर्शनं भवति, चक्षुषः घटेन सह सम्बन्धं विना इदं दर्शनं भवति इत्येतत् मतं तु निराक्रियते शास्त्रकारैः, किन्तु सम्बन्धं स्वीकृत्यैव चक्षुषा ज्ञानं जन्यते, विषयज्ञानं जन्यते इति सर्वेषाम् अस्ति सामान्यरीतिः। परन्तु चक्षुषा घटं पश्यामि इति यत्र ज्ञानस्य विषये व्यवहारः भवति, चाक्षुषज्ञानविषये, तर्हि तस्य ज्ञानस्य उत्पत्ति प्रक्रिया तु किञ्चित् विविधा वर्तते। एवं पश्यन्तु, यदि तार्किकमतं स्वीक्रियते तदा चक्षुरिन्द्रियस्य बहिस्थितस्य घटस्य च यः संयोगः सन्निकर्षः जातः, अनेन सन्निकर्षेण आत्मनि ज्ञानं कथम् उत्पद्यते? यतः सन्निकर्षस्तु संयोगात्मकः चक्षुरिन्द्रिये बहिस्थिते घटे च वर्तते। ज्ञानम् आत्मनि उत्पद्यते समवायसम्बन्धेन। इदं कथं सम्भवति? सामानाधिकरण्यं कार्यकारणयोरपेक्ष्यते। तदा ते घटं विषयमेव स्वीकृत्य सामानाधिकरण्यं ज्ञान सन्निकर्षयोः उपपादयन्ति। विषयतासम्बन्धेन इदमेव ज्ञानं घटे उत्पद्यते, तत्र चक्षुस्सन्निकर्षोऽपि वर्तते। तर्हि कार्यकारणयोः सामानाधिकरण्यम्। अत्र ज्ञानम् आत्मनि उत्पद्यते इति सत्यं, परन्तु
विषयतासम्बन्धेन घटे ज्ञानं सम्पाद्य तत्र चक्षुस्सन्निकर्षः वर्तते इति सामानाधिकरण्यं यत् कल्प्यते इयं प्रक्रिया इति वक्तव्यं। ज्ञानोत्पत्ति प्रक्रिया। ज्ञानं तु आत्मनि उत्पद्यते, तस्य कारणत्वेन अपेक्ष्यते चक्षुर्घट सन्निकर्षः, संयोगरूपसन्निकर्षः इति अयमंशस्तु सर्वेषां दार्शनिकानां साधारणः। एवमेव केचन विषयाः मया अत्र प्रस्तोतव्याः सन्ति। पूर्वमीमांसाशास्त्रं यद् जैमिना प्रणीतं तत्र एकं सूत्रं वर्तते प्रत्यक्षलक्षणस्य अनुवादकम्। सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षम् अनिमित्तं विद्यमानोपलम्भनत्वात् इति सूत्रं प्रणीतमस्ति। तस्य सूत्रस्य तात्पर्यम् अन्यत्र वर्तते। नाम प्रत्यक्षप्रमाणं धर्मविषये ज्ञानं न जनयति इति सूत्रेण उच्यते। एतदपि किमर्थम् उच्यते? विधिरूपं शास्त्रमेव धर्मे प्रमाणम्, अन्यत् किमपि धर्मे प्रमाणं न स्वीकर्तुं शक्यते इति। एतदर्थं प्रत्यक्षं धर्मप्रमाणं न भवति, तन्मूलकम् अनुमानादिकं धर्मप्रमाणं न भवति, किन्तु विधिरूपं शास्त्रमेव धर्मप्रमाणं भवति इत्येतत् साधनाय उक्तम्। परन्तु एतत् कथनावसरे सूत्रे प्रत्यक्षस्य एकं प्रसिद्धं लक्षणं सङ्गृहीतमस्ति। सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षम् इति। अत्र पदानाम् अन्वयः करणीयः भवति। सत्संप्रयोगे नाम सति संप्रयोगे इति वा, सता विषयेण सह, संप्रयोगो नाम सन्निकर्षः, इन्द्रियाणां विषयेण सह यदा सन्निकर्षः भवति तदा पुरुषस्य बुद्धिजन्म भवति, तत् प्रत्यक्षम् इति उच्यते। इन्द्रियसन्निकर्षोत्पन्नं ज्ञानं प्रत्यक्षम् इति यत् लक्षणम्, इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानं प्रत्यक्षम् इति यत् लक्षणम् उच्यते तार्किकैः, अत्र केवलम् अनुवादः कृतः। तेन अस्माभिः इदं ज्ञातुं शक्यते अयं सिद्धान्तः सर्वसाधारणः वर्तते प्रत्यक्षोत्पत्तिविषये। अस्तु, ततः परं किं भवति, असाधारणविषयः कः इति अयमंशः ज्ञातव्यः अस्ति। इन्द्रियार्थसन्निकर्षः प्रत्यक्षज्ञानं प्रति अपेक्ष्यते इति साधारणो विषयः। इन्द्रियेण सह मनसः सन्निकर्षः नाम सम्बन्धः अपेक्ष्यते, मनसा सह आत्मनः सम्बन्धः अपेक्ष्यते, आत्ममनस्संयोगः सर्वज्ञानं प्रति। एवं तार्किकाणां प्रक्रिया अस्ति। प्रायेण इदमपि मीमांसकैरपि अङ्गीकृतमेव। परन्तु विशेषः कः इत्युक्ते, यद् ज्ञानम् आत्मनि जायते तत् आत्मनि जायते, जायमानं ज्ञानम् आत्मनः गुणः, आत्मनः गुणः इति एकः पक्षः अस्ति। आत्मनः परिणामविशेषः इति अपरः पक्षः अस्ति। जायमानं ज्ञानम् आत्मनि समवायसम्बन्धेन उत्पद्यते इति केषाञ्चित् मीमांसकानां पक्षः, नाम प्राभाकराणां पक्षः। तज्ज्ञानं तादात्म्येन आत्मनि उत्पद्यते इति भाट्टमीमांसकानां पक्षः। सन्निकर्षः षड्विधः निरूप्यते प्रत्यक्षस्थले तार्किकैः। षड्विधः सन्निकर्षः न संभवति, किन्तु त्रिविधः सन्निकर्षो भवति, द्विविधो वा इति भाट्टमीमांसकाः निरूपयन्ति। एतत् सर्वं प्रक्रिया भेदः इति आयाति। इदानीं यद् ज्ञानम् उत्पद्यते तद् ज्ञानं कथम् अस्माभिर्ज्ञायते इति अयमपि विषयः एकः विचारस्य विषयो भवति। तत्रापि प्रक्रियाभेदो वर्तते इति ज्ञातव्यं। सिद्धान्तभेदः अस्ति। इदानीं प्रारम्भं गच्छामः। पुरतः कश्चन घटः अस्ति, अहं तं चक्षुषा पश्यामि।
मम चक्षुषा घटदर्शनं जातम्। अस्य कोऽर्थः चक्षुः तत्र दर्शनं प्रति घटदर्शनं प्रति कारणम्, अत्र विप्रतिपत्तिरेव नास्ति। घटदर्शने जाते किं भवति, तस्य कार्यम् अयं घटः इति मया व्यवहर्तुं शक्यते। ज्ञानस्य कार्यं भवति स्वविषये व्यवहारः, तर्हि ज्ञानेन अयं घटः इति मया वक्तुं शक्यते। परन्तु इदं यद् घटदर्शनं जातं तद् जातम् इति मया वक्तव्यं चेत् तदा घटज्ञानस्य ज्ञानं मम अपेक्षते। घटविषये यदि कश्चन व्यवहारः मया प्रवर्तनीयः, घटः अस्ति अथवा नास्ति, अत्र पुरतः वर्तते इत्यादि किमपि घटविषये मया यदि कोऽपि व्यवहारः कर्तव्यः, तदा तत्र घटविषयकं ज्ञानम् अपेक्षते। यदा घटज्ञानं चक्षुरादिना सम्पन्नं तदा तस्य ज्ञानस्य अपि व्यवहारः भवति, ज्ञानविषयेपि अहं जानामि इति। तर्हि एतदर्थं किम् अपेक्षते, तत्र चक्षुरादिकम् अपेक्षते वा अन्यदपेक्षते वा इति विषयेपि विप्रतिपत्तिरस्ति। तत्र अहं प्रथमतः प्राभाकरमीमांसकानां मतम् उपस्थापयामि संक्षेपतः, अनन्तरं भाट्टमीमांसकानां मतं किं वर्तते इति प्रदर्शयिष्यामि। प्राभाकराः वदन्ति चक्षुषा घटदर्शनं जातं, घटदर्शनेन घटः व्यवहारयोग्यः भवति, सः प्रकाश्यते। घटदर्शनं यज्जातं ज्ञानं तत् आत्मनि समवायसम्बन्धेन उत्पन्नं, तस्य व्यवहारार्थम् अन्यत् ज्ञानं नापेक्ष्यते। घटस्य व्यवहारार्थं घटः अस्ति चेत् न पर्याप्तः, घटस्य ज्ञानम् अपेक्षितं। घटस्य ज्ञाने जाते तस्य ज्ञानस्य विषये व्यवहारार्थम् अन्यत् ज्ञानं नापेक्ष्यते। इदमेव ज्ञानस्य स्वप्रकाशत्वं नाम। घटः स्वयं न प्रकाशते, स्थितोपि घटः न प्रकाशते, ज्ञाने सति प्रकाशते। ज्ञानं कथं प्रकाशते, ज्ञानम् अस्ति चेत् प्रकाशते एव। ज्ञानम् अस्ति चेत् पुनः तस्य ज्ञानं नापेक्ष्यते, ज्ञानान्तरं नापेक्ष्यते, अतः ज्ञानस्य स्वप्रकाशत्वम् इति उच्यते। इदानीं ज्ञानं स्वप्रकाशम् इति यदा उच्यते तर्हि तस्य ज्ञानस्य ज्ञानमपि ज्ञानमेव भवति, अन्यज्ञानं न। तदा ज्ञानस्य ज्ञानं यदि ज्ञानं भवति तदा ज्ञानस्य यथा घटो विषयः तथा स्वस्वरूपमपि विषयः। तावदेव न, यदा ज्ञानं ज्ञायते तदा नियमेन ज्ञाता अपि ज्ञायते। अहं घटं पश्यामि इति अस्माकम् अनुभवः, तत्र संशयः एव कदापि न भवति। तर्हि घटज्ञानस्य यः आश्रयः वर्तते ज्ञाता, सोऽपि ज्ञाता तस्मिन्नेव ज्ञाने विषयः। तस्मात् प्रत्येकम् एकैकमपि ज्ञानं त्रितयविषयकं भवति। घटादिः विषयः एकः, तस्य विषयः स्वरूपमेव अपरो विषयः आत्मा। तदा ज्ञानस्य आश्रयभूतः यः ज्ञाता अस्ति आत्मा, सोऽपि विषयः। एवञ्च सर्वं ज्ञानं ज्ञातृ ज्ञान ज्ञेय विषयकम् इति प्राभाकराणां सिद्धान्तः अनूद्यते तार्किकग्रन्थेषु। अयं सिद्धान्तः तार्किकैः अनूद्यमानः प्राभाकराणाम् इति अवश्यं वक्तव्यमस्ति। तथा उक्तम् अद्वैतसिद्धिव्याख्यायां चन्द्रिकायाम्। यतचीन प्राभाकराणां ग्रन्थे कथं वर्तते इत्युक्ते, ज्ञानं स्वयं प्रकाशते, स्वयं प्रकाशमानस्य सम्बन्धात्, विषयतारूपसम्बन्धात् विषयोऽपि तेन सह प्रकाशते। आश्रयत्वरूपसम्बन्धात् ज्ञानाश्रयः आत्मापि तेन सह प्रकाशते।
परन्तु ज्ञानस्य विषयः घटादिरेव, न तु आत्मा नापि ज्ञानम् इति तेषां सिद्धान्तः। नाम त्रितयविषयकत्वं मुख्यवृत्त्या ज्ञानस्य ते न स्वीकुर्वन्ति। तत्र इदं कारणं प्रदर्शयन्ति, अनुभवः परीक्ष्यतां, चक्षुषा घटं पश्यामि अहम्। अस्तु, किं पश्यसि इति पृष्टे घटं पश्यामि इति सः वदति। घटं पश्यामि इति अयं शब्दः कस्य उल्लेखं करोति? चक्षुषा तस्य यद् ज्ञानं जातं, यद् विषयकं ज्ञानं जातं, तस्य ज्ञानस्य उल्लेखः अनेन शब्देन क्रियते, घटं पश्यामि इति। कोऽपि एवं वदति वा? अहं चक्षुषा आत्मानं पश्यामि अथवा चक्षुषा ज्ञानं पश्यामि, एवं कोऽपि वदति? अहं घटं पश्यामि चक्षुषा, अहं घटम् एव पश्यामि, न तो आत्मानं चक्षुषा पश्यामि, चक्षुषा न पश्यामि इत्यस्ति लोके अनुभवः। यदि ज्ञानस्य चक्षुषा जातस्य ज्ञानस्य घटो यथा विषयः तथा ज्ञाता आत्मापि विषयः स्यात्, ज्ञानस्य यत् स्वरूपं तदपि विषयः स्यात्, तदा ज्ञानं पश्यामि, आत्मानं पश्यामि, मम आत्मदर्शनं जातम् इति व्यवहारापत्तिः। अतः प्राचीनप्राभाकराः एतद्दोषवारणाय किं वदन्ति? यः विषयः भवति सः केवलं घटादिरेव, बाह्यः विषयः, ज्ञानस्य विषयः, ज्ञानस्य कर्मकारं। ज्ञानं यदि धात्वर्थत्वेन क्रिया इति उच्यते तदा तस्य कर्मकारकं भवति बाह्यः विषयः। तेन घटं जानामि इति द्वितीय प्रयोगः उपपद्यते। परन्तु ज्ञानं यत् तस्मिन् समये प्रकाशते, ज्ञानस्य आश्रयः यः आत्मा प्रकाशते, इदं द्वयमपि तस्य ज्ञानस्य विषयः नैव भवति। तर्हि कथम्? अयमेकः अंशः अस्ति। स्वप्रकाशस्य अयं स्वभावः यत् स्वयं प्रकाशमानः स्वसम्बद्धमपि प्रकाशयति। आलोके अस्माभिरेवं दृश्यते। अंधकारे घटः स्थितो भवति चेत् चक्षुषा सः न दृश्यते। यदा तत्र आलोकः सम्पाद्यते तदा सः घटः दृश्यते। अस्तु, चक्षुषा घटः यदा दृश्यते तदा आलोकयुक्तः सः दृश्यते न वा? नाम आलोकोऽपि दृश्यते, आलोकेन व्याप्तः घटः अपि अस्माभिर्दृश्यते। तर्हि अत्र आलोकस्य दर्शनं यज्जायते तत्र किम् आलोकान्तरस्य अपेक्षा अस्ति? नास्ति। आलोकस्य कृते आलोकस्य अपेक्षा नास्ति। अतः आलोको दृश्यते, आलोकेन सम्बद्धो घटोऽपि दृश्यते। तर्हि अस्मिन् स्थले वयम् एवं नियमं पश्यामः यत् प्रकाशः यः भवति सः स्वयं प्रकाशमानः सन् स्वसम्बद्धमपि प्रकाशितं करोति इत्येतत् अस्माभिः ज्ञायते। एवञ्च आलोकः स्वयं प्रकाशते, स्वसम्बद्धं घटमपि प्रकाशमानं करोति। एवञ्चेत् स एव न्यायः अत्रापि आनीयताम्। ज्ञानमपि प्रकाशः। ज्ञानप्रकाशः किं करोति? विषयतया स्वसम्बद्धं घटादिकम् अपि प्रकाशितं करोति, आश्रयतया स्वसम्बद्धम् आत्मानमपि प्रकाशयति, आत्मानमपि प्रकाशितं करोति। प्रकाशयति इत्युक्ते कर्मता स्यात्, परन्तु कर्मत्वे मम तात्पर्यं नास्ति। ज्ञानस्य आश्रयत्वेन आत्मा प्रकाशते, ज्ञानस्य विषयत्वेन घटादिः प्रकाशते, ज्ञानं तु स्वयं प्रकाशते, न विषयत्वेन नापि आश्रयत्वेन इत्येतत् तेषां मतम्। अपरः एकः अंशः तत्र अयमपि अंशः ज्ञातव्यः अस्ति। अयम् अंशः अपि कयाचित् रीत्या सर्वमतसाधारणः इति वक्तव्यं भवति। कः अंशः इति पश्यामि। यदा ज्ञानस्य स्वप्रकाशता अङ्गीकृता तदा ज्ञानं
स्वांशे अपरोक्षम एव। अपरोक्षम ज्ञानं द्वेधा, अपरोक्षम परोक्षं च। इदं प्रसिद्धमस्ति। चक्षुषा घटदर्शनं जायते, तत्र तु घटस्य दर्शनम् इदम् अपरोक्षात्मकं वर्तते। परन्तु यदा वह्निः धूमेन अनुमीयते तत्र वह्नेः ज्ञानं जायते, तत्र इदं ज्ञानं वह्नेः प्रत्यक्षज्ञानम् इति नोच्यते, अपरोक्षज्ञानम् इति नोच्यते। तत्तु परोक्षं ज्ञानं। तर्हि इदानीम् उभयत्रापि एकं ज्ञानम् अपरोक्षम्, एकं ज्ञानं परोक्षम् इति उच्यते खलु। एतद्द्वयमपि विषयमपेक्ष्य इति स्वीकर्तव्यम्, न तु ज्ञानमपेक्ष्य ज्ञातारं वा अपेक्ष्य। यतः जायमानं सर्वमपि ज्ञानं तत् अनुभवात्मकं वा भवतु स्मृत्यात्मकं वा भवतु, सर्वमपि ज्ञानं स्वांशे अपरोक्षमेव भवति। सर्वमपि स्वयं प्रकाशते। स्वयं प्रकाशते चेत् तत् नित्यापरोक्षं भवति, कदापि परोक्षं न भवति। एवं तदाश्रयः यः आत्मा सोऽपि नित्यम् अपरोक्षो भवति, कदापि परोक्षो न भवति इति तेषां सिद्धान्तः। घटस्य मया चक्षुषा ज्ञानं प्राप्यते, तदा घटस्य तज्ज्ञानं घटांशे प्रत्यक्षम् इति उच्यते। घटः तत्र अस्ति इति तदीय कार्यदर्शनेन मया अनुमीयते, तदा घटस्य तज्ज्ञानं घटांशे अनुमित्यात्मकम्। घटस्य तत्र सत्ता मया केनचित् वाक्येन अवगम्यते, तदा तज्ज्ञानं भवति शाब्दं ज्ञानम्। एवम् अनया रीत्या कदाचित् अर्थापत्या एतत् घटो यदि न स्यात् तर्हि कथम् अत्र जलाहरणजन्यं कार्यं स्यात् इत्यादि अर्थापत्या मया घटस्य सत्ता निश्चीयते। अत्र सर्वत्रापि घटविषये तज्ज्ञानं नानाविधप्रमाणजन्यं विजातीयं विजातीयं भवेत्, परन्तु सर्वमपि ज्ञानं विषयं पुरस्कृत्य परोक्षम् अपरोक्षम् अनुमितिः शाब्दत्वं सर्वं भजते, न तु स्वांशं स्वीकृत्य। स्वांशे तु सर्वमपि ज्ञानम् अपरोक्षम्। एवं ज्ञानस्य आश्रयः यः आता तद् ज्ञाता वर्तते, तद्विषयेपि तज्ज्ञानं सर्वमपि तद्विषये इति न वक्तव्यं, ज्ञातापि सर्वत्र अपरोक्षतया भाति इति प्राभाकराणां प्रक्रिया। नैयायिकमते यदि गच्छामः तदा ज्ञानं पूर्वोक्तरीत्या विषयांशे प्रत्यक्षं परोक्षम् अनुमितिः शाब्दम् एवं नानाविधं भवति, परन्तु जायमानस्य अस्य ज्ञानस्य सर्वस्यापि स्वयं प्रकाशता तन्मते नास्ति। तस्य ज्ञानस्य व्यवहारार्थं तु पुनः ज्ञानान्तरं स्वीकरणीयं वर्तते। तज्ज्ञानम् अनुव्यवसायात्मकम् इति नैयायिकैः स्वीक्रियते। अनुव्यवसायो नाम ज्ञानविषयक मानसप्रत्यक्षं। नाम यद् ज्ञानमस्ति तत् आत्मधर्मः, आत्मविशेषगुणाः ये योग्याः भवन्ति तेषां मानसप्रत्यक्षं स्वीक्रियते नैयायिकैः। एवञ्च मनो नाम अन्तरिन्द्रियमेकं, तत् तेन इन्द्रियेण तस्य सुखादेः यथा अपरोक्षं ज्ञानं जायते तथा ज्ञानस्यापि अपरोक्षं ज्ञानं जायते। अतः मानसप्रत्यक्षं भवति ज्ञानं। परन्तु यदा ज्ञानं भवति तदा अवश्यं तद्विषयकं मानसप्रत्यक्षं भवत्येव इति नियमः नास्ति, न वक्तुं शक्यते। यतः इदानीं घटदर्शनं जातं, तर्हि तदग्रिमक्षणे प्रायः क्षणद्वयविलम्बेन घटदर्शनस्य मानसप्रत्यक्षं भवेत्। घटदर्शनेन घटज्ञानस्य मानसप्रत्यक्षं यदा जातं, ततः परं तस्य मानसप्रत्यक्षस्य पुनः दर्शनयोग्यता अस्ति, परन्तु तस्यापि मानसप्रत्यक्षं पुनः भवति इत्युक्ते एवम् अनवस्था स्यात्, विषयान्तरप्रत्यक्षं न स्यात्, अन्यत्र विषयान्तरसञ्चार एव न स्यात् इति कृत्वा ज्ञानस्य यदि प्रत्यक्षं भवति तर्हि मनसा भवति,
किन्तु जातस्य ज्ञानस्य अवश्यं प्रत्यक्षं भवति इति नियमः नैयायिकैः नाङ्गीक्रियते। एवञ्च यत्र कदाचित् एवमपि स्यात् मम घटदर्शनं जातं परन्तु मयैव न ज्ञातं घटदर्शनं जातं वा न वा इत्यपि काचन अवस्था सम्भाव्यते। एवं सुषुप्ति अव्यवहित प्राक्षणे यद् ज्ञानं जातं तस्य ज्ञानस्य तु अनुव्यवसायः नैयायिकमते नास्त्येव इति कृत्वा तद् ज्ञानं नैव ज्ञायते। तर्हि ईदृशस्थले तेषां फलभेदः वर्तते। प्राभाकराणां का स्थितिः इत्युक्ते अप्रकाशमानं ज्ञानमेव न भवति। ज्ञानस्य ज्ञानार्थं नाम प्रकाशार्थम् अन्यत् ज्ञानं नापेक्षते इति यदा ते सिद्धान्तं स्थापयन्ति तदा ज्ञानविषये अप्रकाशमानं किञ्चित् ज्ञानम् अस्ति चेतत् सर्वथा नास्ति एतेषां पक्षे। एवञ्च सुषुप्ति अव्यवहित पूर्वकाले वा भवतु अथवा अन्यत्र वा भवतु जागरितादिकाले कुत्रापि भवतु ज्ञानं जातं चेत् तत् प्रकाशते एव, अज्ञायमानं न तिष्ठति ज्ञानम् इति अयं प्राभाकराणां ज्ञानस्वप्रकाशत्ववाद पक्षः अस्ति। अस्तु, अत्रैव भाट्टमीमांसकाः किं वदन्ति इति पश्यामः। ते किं वदन्ति, ज्ञानं तु उत्पद्यते आत्मनि, ज्ञानम् आत्मनः गुणः इत्यपि वयं स्वीकुर्मः। गुणः अपि सन् सः गुणः गुणिना आत्मना सह तादात्म्यसम्बन्धवान् भवति। गुणगुणिनोः तादात्म्यं स्वीक्रियते भाट्टैः। समवायः इति यः सम्बन्धः प्राभाकरैः तार्किकवद् अङ्गीकृतः सः सम्बन्धः भाट्टैः नाङ्गीक्रियते। तर्हि आत्मगुणः आत्मतादात्म्यापन्नम् इदं ज्ञानं भवेत्। पूर्वोक्तरीत्या उत्पद्यते। अयं गुणः आत्मनः कश्चित् परिणामरूपः इत्यपि तैः अङ्गीकृतमस्ति। आत्मनः ज्ञानरूपेण परिणामः। अयं विषयः मया आत्मवादः इति यदा आगच्छति आत्मस्वरूपं तदा किञ्चित् निरूपयिष्यते। वस्तुगत्या अयं यः बोधः भवति ज्ञानमिति तद् ज्ञानं यस्य चैतन्यम् इति नामधेयं क्रियते तद् आत्मनः स्वरूपं न, किन्तु आत्मनः परिणामविशेषः। आत्मनः परिणामविशेषो भवति चेत् तत् परिणामक्रिया इत्यपि वक्तुं शक्यते। अतएव जानाति इति क्रियापदप्रयोगेण व्यवह्रियते ज्ञानम्, अथ च गुणः इत्यपि वक्तुं शक्यते भाट्टमते। एवं तेषां प्रक्रिया। अतएव अयम् आत्मा यः वर्तते वस्तुगत्या सः सर्वांशेन ज्ञानात्मतया न परिणतो भवति, किन्तु किञ्चिदंशेन। अतः यदंशेन सः परिणतः सः शरीरान्तर्वर्ती भागः, सः एव ज्ञानम्। इदमपि सर्वमते अङ्गीकर्तव्यम्। ज्ञानम् आत्मनि यदा जायते तदा आत्मा तु विभुः। प्राभाकरं मीमांसकमते वेदान्तिमते सर्वत्रापि आत्मा विभुः वर्तते। तर्हि ज्ञानं सर्वत्र जायते वा इति सर्वत्र न जायते। शरीरदेशावच्छेदेन नाम शरीरस्य अन्तर्भागे एव ज्ञानम् आत्मनि जायते। परिणामादिकमपि एवमेव इति अयमपि एकः सिद्धान्तः सार्वत्रिकः वर्तते, अस्माभिः स्मरणीयः। परन्तु भाट्टमीमांसकमते अयं यः ज्ञानाकारः आत्मनः परिणामः आत्मनः गुणो वा सः न प्रत्यक्षः स्वीक्रियते, प्रत्यक्षः नास्ति। भाष्ये शाब्रभाष्ये एवमस्ति वाक्यम् अनाकारामेव बुद्धिम् अनुमिमीमहे इति एकत्र वर्तते। बुद्धिर्नाम ज्ञानम्। ज्ञानम् अस्माभिः अनुमीयते। तावदेव न कोऽपि ज्ञाता घटज्ञानकाले ज्ञानं पश्यति, ज्ञाते तु घटे पश्चात् ज्ञानम् अनुमिनोति। इदमपि भाष्ये उक्तमस्ति। एतदाधारीकृत्य भाट्टमीमांसकानां
प्रक्रिया प्रचलति तैरुच्यते चक्षुषा घटदर्शनात्मकं यत् ज्ञानम् आत्मनि जनितं तदा तेन ज्ञानेन घटः एव प्रकाशितो भवति। तस्मिन् घटः ज्ञानमपि अप्रकाशमानमेव घटं प्रकाशयति। घट एव तदानीं दृश्यते। अतएव व्यवहर्ता एवं व्यवहरति। किं चक्षुषा दृश्यते? घटः। घट एव दृश्यते, घट एव दृश्यते। ज्ञानं दृश्यते किं? ज्ञानं न दृश्यते। ज्ञानं न दृश्यते, घट एव दृश्यते। तथा च ज्ञानं तदा न दृश्यते, न ज्ञायते इति। तर्हि कथं ज्ञानम् अवगच्छति? ज्ञानविषयकव्यवहारः कथं? ज्ञाते तु अनुमानाद् अवगच्छति इति शाबरभाष्यं। तदनुसारेण विषयः यदा ज्ञातो भवति, ज्ञातं विषयं पुरस्कृत्य विषयस्य ज्ञातता संपादकं ज्ञानम् अनुमीयते। एवञ्च ज्ञानेन विषयस्य ज्ञातता सम्पाद्यते, येन विषयः ज्ञातो भवति। अस्य ज्ञातत्वम् इति यः धर्मः उक्तः तस्य प्राकट्यम् इत्यपि व्यवहारः अस्ति। ज्ञानजन्यः विशेषः अयमेव विषये। एतच्च पूर्वमीमांसकप्रक्रियया एवम् अस्माभिः अवगम्यते। ज्ञानस्य विषयः कर्म भवति खलु। घटं जानामि इत्यत्र ज्ञाधात्वर्थं प्रति घटस्य कर्मत्वमुच्यते। तत्र कर्मत्वं नाम किं? क्रियाजन्यफलशालित्वं कर्मत्वं, धात्वर्थक्रियाजन्यफलशालित्वम् अपेक्षते। तत्र किं फलं ज्ञानेन घटे जनितम् इत्युक्ते घटः पूर्वम् अज्ञातः आसीत्, नाम तत्र ज्ञातत्वं नासीत्। ज्ञाने जाते घटे ज्ञातत्वम् आगतम्। ज्ञानेन घटे ज्ञातत्वरूपः धर्मः सम्पादितः। अतएव ज्ञानक्रियां प्रति घटस्य तादृशक्रियाजन्य ज्ञातत्वरूपफलशालिनः ज्ञानक्रियां प्रति कर्मत्वम्। अतएव कर्मत्वबोधकक्रियायाः प्रयोगः अस्ति। द्वितीयायाः प्रयोगः अस्ति घटं जानामि, घटो ज्ञातः इत्यादि व्यवहारः भवति। ज्ञातत्वम् इति एकः विशेषः अंशः ज्ञानाद् भिन्नः तैः स्वीकृतः। तद्वशात् ज्ञानम् अनुमीयते, कार्येण कारणम् अनुमीयते इति रीत्या तेषां ज्ञानं नित्यानुमेयं जातं। किमपि ज्ञानं प्रत्यक्षात्मकम्, अनुमित्यात्मकं, शाब्दं, स्मृत्यात्मकं किमपि ज्ञानं स्वतः न ज्ञातुं शक्यते, प्रत्यक्षं न भवति। विषयांशे तु सर्वैः ज्ञानैः स्वयोग्यतानुसारेण ज्ञातता उत्पाद्यते। तादृशज्ञाततामादाय अस्माभिः तज्जनकं ज्ञानम् अनुमेयं भवति। परोक्षस्थलेपि ज्ञातता आयाति, परोक्षज्ञानस्थलेपि। परोक्षज्ञाने कदाचित् अस्माभिः विषयः परोक्षः अपरोक्षः इति व्यवह्रियते। तादृशस्थले विषयगततया अपरोक्षत्वं प्रत्यक्षत्वम् इदं द्वयमपि निर्वचनीयम् इति अयम् अंशः अस्माभिः भाट्टप्रक्रियानुसारेणैव ज्ञायते। ज्ञानात् विषये आहितः कश्चन अंशः अस्ति। अयम् अंशः घटगतप्रत्यक्षत्व परोक्षत्वरूपेण तत्र तत्र व्यवह्रियते। परोक्षज्ञानेन जातः परोक्षः, ज्ञानं तु स्वतः न ज्ञायते तस्मिन् समये। इदं स्वीकृत्य वेदान्तिमतेपि विषयगतप्रत्यक्षत्वं ज्ञानगतप्रत्यक्षत्वम् इति द्वेधा निरूपणं प्रक्रियायां दृश्यते। तथा च विषयगतो विशेषः कश्चन ज्ञानेन आहितो भवति इति अयमंशः भाट्टमीमांसकैः तत्र कल्पितः अस्ति। नाम एतादृश विचारस्य प्रारम्भः कृतः भाट्टमीमांसकैः। ज्ञानं पश्चात् अनुमेयम् इति यदुक्तं तत्र अनुव्यवसायः तेषां नास्ति। मानसप्रत्यक्षगम्यत्वं ज्ञानस्य तैः नाङ्गीकृतं, धर्माधर्मवत् अतीन्द्रियत्वम् अङ्गीकृतम्। यदि एवम् अर्थः स्वीक्रियते तर्हि अस्माकम् अनुभवविरोधः भवति इति बहवः तत्र शङ्कां कुर्वन्ति। अहं घटं पश्यामि इति झटित्येव दृश्यते। चक्षुरुन्मीलनसमनन्तरमेव घटदर्शनं भवति।
घटदर्शनसमनन्तरं मया यदि घटज्ञानं जातं न वा मम इति अनुमेयं तर्हि कश्चन विलम्बः स्यात्। अनुमान अप्रवृत्तिदशायां यदा व्याप्तिज्ञानं नास्ति, पक्षधर्मताज्ञानं नास्ति, तदानीं मम घटदर्शने जातेपि घटज्ञानं जातं न वा इति संशयादिकं प्राप्यते। एतादृश आपत्तिः अस्ति। एतादृश आपत्तिवारणं भाट्टमीमांसकाः एवं कुर्वन्ति। अत्र यद् घटस्य ज्ञातता या अस्ति सा प्रत्यक्षसिद्धा। प्रत्यक्षसिद्धा इत्युक्ते इदं कथं? घटस्य ज्ञातता विषये भाट्टानां मतद्वयम् अस्ति। ज्ञाततायाः स्वप्रकाशत्वं स्वीकार्यम्। प्राभाकरैः ज्ञानस्य यथा स्वप्रकाशत्वं स्वीक्रियते तथा ज्ञाततायाः स्वप्रकाशत्वम् इति एकः भाट्टमीमांसकानां पक्षः अस्ति। अन्येषाम् एकदेशिनां पक्षः अस्ति ज्ञातता अपि सन्निकर्षवशादेव पुनर्ज्ञायते। यथा घटस्य चक्षुषा दर्शनं भवति तदा चक्षुस्सन्निकर्षः संयोगरूपः घटे वर्तते। संयोगरूप चक्षुस्सन्निकर्षात् घटो दृश्यते। तद्वदेव ज्ञानेन तत्र आहिता ज्ञातता अपि चक्षुसंयुक्त तादात्म्यरूप सन्निकर्षवशात् चक्षुषैव दृश्यते इति ते वदन्ति। परन्तु अत्र कश्चन दोषः आयाति। यदा घटस्य चक्षुषा दर्शनं नाम ज्ञानं सम्पादितं, ज्ञानं जनितं, तस्मिन् क्षणे चक्षुर्घटसन्निकर्षः अपगच्छति। तदा घटस्य दर्शने सम्पन्ने अपि तदीय ज्ञातता, घटो ज्ञातः इति तदीय ज्ञातता न ज्ञातुं शक्येत। यतः ज्ञाततायाः दर्शनार्थं सन्निकर्षः अपेक्षते, चक्षुसन्निकर्षः। चक्षुसन्निकर्षस्तु इदानीं ज्ञानजननोत्तरमपि यदा भवति तदा क्षणत्रयपर्यन्तम् अपेक्षा वर्तते। ज्ञानस्य उत्पत्ते घटदर्शनस्य उत्पत्तेः प्राक्क्षणे चक्षुर्घट संयोगः अपेक्षते। तदनन्तरं अनन्तरक्षणे घटस्य दर्शनरूपं ज्ञानं तेन जनितं। तदनन्तरक्षणे तेन ज्ञानेन घटे ज्ञातताख्यः अतिशयः जननीयः अस्ति। तर्हि तृतीयक्षणः अयं। चक्षुस्संयुक्त तादात्म्यरूपसन्निकर्षवशात् ज्ञाततायाः दर्शनं भवेत् इति वक्तव्यं। तर्हि क्षणविलम्बो भवति इति स्वीक्रियते। तत्र क्षणविलम्बो भवतु, चिन्ता नास्ति। सः क्षणविलम्बः अस्माभिः नावगम्यते कालस्य अत्यन्तं सूक्ष्मत्वात्। इत्येवं रीत्या केचन परिहरन्ति। केचन एतद् विषये अस्वारस्यं मत्वा ज्ञाततायाः स्वयं प्रकाशमानत्वं स्वीकुर्वन्ति। एवं द्वेधा मीमांसकेषु प्रक्रिया वर्तते भाट्टमीमांसकेषु। परन्तु ज्ञानस्य स्वप्रकाशत्वं किमर्थं न स्वीक्रियते? ज्ञाततायाः स्वप्रकाशत्वम् अन्ततो गत्वा स्वीक्रियते चेत् तदपेक्षया तज्जनकज्ञानस्यैव स्वप्रकाशत्वमस्तु को दोषः इति पृष्टे तेषाम् इदं समाधानं भवति। प्रकाशमानत्वे प्रमाणमेव नास्ति, प्रमाणं नास्ति इति ते वदन्ति। प्रमाणं नास्ति। यदि अनुमानं क्रियते अनुकूलतर्को नास्ति, किञ्च प्रयोजनमपि वर्तते ज्ञानस्य अनुमानेन सिद्धौ। कथम् इति पश्यामः। यदि ज्ञानं विषयः एतद्द्वयमपि प्राभाकरेण यथा उक्तं तथा सहैव प्रकाशेत। तेषां तु वर्तते ज्ञानं विषयः आत्मा त्रयमपि सहैव प्रकाशते इति। तर्हि बौद्धाः इदं वदन्ति सहोपलम्भ नियमात् अभेदो नीलतद्धियो इति। तेषाम् एकः श्लोकः अस्ति। ययोः सहोपलम्भ नियमः, नियमेन सहोपलम्भः, तयोः भेदो नास्ति। तथा च किं भवेत्?
ज्ञानस्य तद्विषयस्य च भेदो न स्यात्। अस्माकं तु घटज्ञानस्य घटस्य च भेदः अपेक्षते। तर्हि बौद्धरीत्या ज्ञानस्यैव आकारः घटः, अतः अभेदो वर्तते इति या प्रक्रिया अस्ति, तां प्रक्रियां प्रतिषेद्धुं भाट्टैः किं क्रियते, ज्ञानं नैव उपलभ्यते इति ज्ञानोपलम्भः अपलभ्यते। ज्ञाने सति विषयः उपलभ्यते, विषयविषयकः व्यवहारो भवति, ज्ञानविषयकव्यवहारः तेन न भवति। ज्ञानं तु पश्चात्, ज्ञाते तु पश्चात् अवगच्छति, ज्ञानम् अवगच्छति इति प्रक्रियाम् आरचितवद्भिः भाट्टैः एवं रीत्या तस्य तात्पर्यं वर्ण्यते। यद् ज्ञानस्य स्वयं प्रकाशत्व अपलापः अस्माभिः किमर्थं कृतः इत्युक्ते, बौद्धाभिमत सहोपलम्भ नियमात् अभेदो नीलतद्धियोः इति यः आक्षेपः वर्तते, नाम ज्ञानज्ञेययोः अभेदः इति, तम् अभेदं वारयितुमेव तदीय हेतुः असिद्धः इति कथयितुं सहोपलम्भः एव नास्ति, कुतः सहोपलम्भ नियमः इति बोधयितुम् एवम् आश्रितम्। इदानीम् इयं रीतिः अस्माभिः मीमांसकमते दृष्टा ज्ञानोत्पत्तिविषये। वेदान्तिविषये किञ्चित् पश्यामः। पूर्वं ज्ञानम् आत्मसमवेतो गुणः इति प्राभाकरमतम् अस्माभिः ज्ञातम्, तच्च स्वप्रकाशम् इति। अनन्तरं भाट्टमतेन आत्मनिष्ठः एव भवति ज्ञानः गुणः, ज्ञानं गुणः, अथवा क्रियारूपं वा भवतु ज्ञानं, तत् आत्मनिष्ठो गुणः अथवा आत्मनः धर्मः इत्यत्र संशयो नास्ति। आत्मधर्मत्वेन स्वीकुर्मः, क्रियारूपः धर्मः भवतु गुणरूपो वा भवतु चिन्ता नास्ति, एवं स्वीकुर्मः इति दृष्टम्। यदा वेदान्तिनः आगच्छन्ति तदा ते अत्र ज्ञानद्वयं सम्पादयन्ति। वस्तुतः जायमानं ज्ञानम् आत्मधर्मः नैव भवति। जायमानं यद् ज्ञानमस्ति तत् अन्तःकरणस्य धर्मः। तेषां मते अन्तःकरणम् इति मनः यत् अङ्गीकृतमस्ति तत् स्थानीयं मनःशब्दवाच्यमपि तद्भवति, तदेव अत्र तत् द्रव्यं वर्तते, तदेव अत्र ज्ञानस्य आश्रयः, जन्यज्ञानस्य आश्रयः। अस्तु, जन्यज्ञानं नाम किम्? इतः प्राक् अस्माभिः अन्तःकरणस्य ज्ञानाश्रयत्वं न कुत्रापि श्रुतमस्ति, परन्तु इदानीम् एते तथा वदन्ति। तत् कथम् इति किञ्चित् निरूपयामः। अहं जानामि इति खलु अस्माकम् अनुभवः। एवम् अहं जानामि इति वाक्यजन्य बोधे किं भासते? अहं ज्ञानस्य आश्रयः। अस्तु, अहं कः? अहम् इत्युक्ते आत्मा, यः वदति सः। तर्हि सः ज्ञानस्य आश्रयः इति खलु सः अनेन अनुभवेन ज्ञायते। तर्हि ज्ञानाश्रयः आत्मा। कथम् अन्तःकरणं मनः ज्ञानस्य आश्रयः इति उच्यते इत्युक्ते अत्र एवं वर्तते। श्रुत्या विविधं ज्ञानं निरूपितं। श्रुतिरेवं वर्तते, न हि द्रष्टुर्दृष्टेर्विपरीलोपो विद्यते अविनाशित्वात्। अत्र पश्यन्तु, द्रष्टुः इति एकं पदमस्ति, द्रष्टुः दृष्टिः इति अपरमेकमस्ति, दृष्टिः इति एकम्। अविनाशित्वं विपरिलोपो न विद्यते इति भागेन श्रुत्या अविनाशित्वम् उच्यते। अविनाशित्वम् इत्युक्ते नित्यत्वं भवति। द्रष्टुः दृष्टेः, द्रष्टुः इत्यस्य दृष्टेः इत्यत्र अन्वयः। द्रष्टुर्दृष्टेः विपरिलोपो नास्ति, विनाशो नास्ति इति श्रुत्या उच्यते। तर्हि विनाशः कस्य नास्ति? द्रष्टुर्नास्ति इति तु सर्वमते सिद्धं। द्रष्टा यः भवति आत्मा, तस्य विनाशो नास्ति। द्रष्टुर्दृष्टेः विनाशो नास्ति इति अत्र उच्यते। अत्रैव किञ्चित् विचारणीयं भवति। तत्र एवमस्ति, द्रष्टा इति पदार्थः यः अस्ति सः किञ्चित् परिशीलनीयः। पश्यति इति द्रष्टा। अत्र दृश्यधातुः
तदनन्तरं कर्तृर्थकः त्रिच् प्रत्ययः इति अंशद्वयं वर्तते दृष्टिशब्दे। तत्र दृशिधातुना यः अर्थः उपस्थाप्यते दर्शनरूपः, तस्य उपरि प्रत्ययेन यः कर्ता उपस्थापितः तेन ज्ञायते सः दृशधात्वर्थः जन्यः इति। यतः क्रियायाः कर्ता यः भवति तत्र कर्तृजन्या भवति क्रिया। तर्हि द्रष्टा इति यः पुरुषः उच्यते तज्जन्यत्वं दृश्यधात्वर्थे यस्य उत्पत्तिरस्ति तस्य विनाशोऽप्यस्ति। एवं चेत् दृष्टेः विपरिलोपो न विद्यते इति श्रुत्यंशेन कस्य विनाशित्वाभावः उच्यते इत्युक्ते दृश्यधातुना यः कर्तृविशेषणतया अर्थः उक्तः दर्शनरूपः तस्य अविनाशित्वं उच्यते, किन्तु द्रष्टुः दृष्टिः दृष्टि इति भिन्नन्तशब्देन यः अर्थः तयद्दर्शनमुक्तं तस्य अविनाशित्वम् उच्यते। तथा च एतद्वाक्यबलात् जन्यदृष्टिः अजन्यदृष्टिः नित्यदृष्टिः इति द्वेधा दृष्टेः भेदः अवगम्यते। एतत् श्रुतिवाक्यम् आधारीकृत्य वेदान्तिनः प्रक्रियां रचयन्ति। तत्र अजन्या या दृष्टिरस्ति नाम नित्या दृष्टिः नाम ज्ञानं तत् आत्मैव, आत्मा नित्यज्ञानस्वरूपः चैतन्यम् इति इदानीं नित्यं ज्ञानमुच्यते, आत्मस्वरूपमेव। अन्येषां मते चैतन्यम् इति जन्यं ज्ञानम् उच्यते स्म। प्राभाकरमतेपि तथैव, भाट्टमतेपि तथैव। आत्मा चैतन्यस्वरूपः न तयोर्मते, किन्तु वेदान्ति मते आत्मा एव ज्ञानम्, आत्मा चैतन्यात्मक नित्यज्ञानरूपः अस्ति। तर्हि नित्यज्ञानमेव अस्ति चेत् अनिद्रष्टा इत्यत्र दर्शनकर्तृत्वं तस्मिन् कथम् इत्युक्ते तत्र तदर्थं तद्दर्शनमिति अनित्यं ज्ञानम् अपरं सम्पाद्यते। तत् किमित्युक्ते तदेव अन्तःकरणस्य परिणामरूपं। तत्र प्रमाणानाम् उपयोगः। नित्यज्ञाने प्रमाणानां कोऽपि उपयोगः नास्ति। प्रमाणैः यत् परमात्मकं ज्ञानं जननीयमस्ति तत् परमात्मकं ज्ञानं तु वृत्तिरूपं भवति, न तु आत्मस्वरूपं ज्ञानं। तथा च किं भवति इत्युक्ते पूर्वोक्तरीत्या एव आत्मा मनः इन्द्रिय विषयैः सह यदा सन्निकर्षो भवति तदा ज्ञानम् उत्पद्यते इति वदन्ति खलु। उत्पद्यते, परन्तु किं कुत्र उत्पद्यते? मनसि, अन्तःकरणे उत्पद्यते। उत्पद्यते नाम मनसः कश्चन परिणामविशेषः भवति, विजातीयः परिणामः। श्रुतिः अत्र अनुकूला वर्तते। कामः संकल्पो विचिकित्सा श्रद्धा अश्रद्धा धृतिः अधृतिः हरिः धीः धीः इत्येतत् सर्वं मन एव इति एका श्रुतिः, बृहदारण्यकश्रुतिः। सा श्रुतिः धीरूपेणापि मनः एव परिणमते, अतः सः मनोधर्मः इति उच्यते। एवं भगवद्गीतायाम् इच्छा द्वेषः सुखं दुःखं संघातः चेतना धृतिः एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। एवञ्च तत्र चेतना इति पदेन ज्ञानं स्वीकृतं। तत् क्षेत्रधर्मः। तत्र क्षेत्रं क्षेत्रज्ञः इति आत्मानात्मानौ प्रकृतौ। तत्र क्षेत्रज्ञः भवति आत्मा, क्षेत्रं भवति अनात्मा। अनात्मधर्मत्वेन चेतना परिगणिता। तथा च वेदान्ति मते किं भवति? वृत्तिरूपं ज्ञानं तत्र धीशब्देन उच्यते, गीतावाक्ये चेतना शब्देन उच्यते। तथा च वृत्तिरूपं ज्ञानं यदस्ति तत् अन्तःकरणस्य धर्मः। चैतन्यं यज्ञानमस्ति तत् नित्यं, तत्र प्रमाणव्यापारः कोऽपि नास्ति, सः आत्मा, आत्मा एव। अन्तःकरणस्य इदानीं यदि ज्ञानवत्वं स्वीकृतं तर्हि तस्य जडत्वं कथं? चेतनं भवेत् अन्तःकरणमपि इति न शङ्कनीयं। कुतः? यद् अन्तःकरणमस्ति तस्मिन् यः वृत्तिरूपः परिणामः, वृत्त्या परिणामः जातः नास्ति, किन्तु आत्मा आत्मचैतन्य
चैतन्यं स्वरूपं चैतन्यं प्रतिभासते प्रतिबिंबरूपेण इति उच्यतां। यथा दर्पणे मम मुखं भासते, दर्पणस्य यदि सूर्यप्रकाशे स्थापनं क्रियते तदा दर्पणरूपेण न दृश्यते, तत्र प्रकाशः एव दृश्यते, दर्पणः प्रकाशात्मतया दृश्यते, तथा भ्रान्तिर्जायते। तद्वत् अत्रापि इदं यत् अन्तःकरणस्य ज्ञानं जातं वृत्तिरूपः परिणामः यः जातः सः इदानीम् आत्मप्रतिफलनवशात् आत्मचैतन्यप्रतिफलनवशात् ज्ञानात्मकतया भाति। एवञ्च मुख्यं ज्ञानं तन्नास्ति। यथा रज्ज्वां सर्पस्य अध्यासात् रज्जुः सर्प इति प्रकाशते, तथा अन्तःकरण परिणामभूता वृत्तिः आत्मस्वरूपज्ञानवशात् कथं भासते? ज्ञानमिति भासते, ज्ञानमिति प्रकाशते। एवं तेषां प्रक्रिया अस्ति। विस्तरेण वर्तते, इतोपि बहु वर्तते। अस्तु, अन्यः इदानीं प्रक्रियायां वेदान्तिगतः विशेषो वक्तव्यः। इतः प्राक् कुत्रापि अयमंशः नोक्तः। इन्द्रियस्य विषयेण सह, चक्षुरादि इन्द्रियस्य विषयेण सह यदा सन्निकर्षो भवति तदा केवलम् इन्द्रियविषयसन्निकर्षमात्रेण ज्ञानं न जायते, किन्तु मनः यदस्ति इन्द्रियेण संयुक्तं तत् इन्द्रियेण संयुक्तं सत् विषयदेशपर्यन्तं गच्छति। विषयस्यापि मनसा सह सन्निकर्षः अपेक्षते, मम सम्बन्धः अपेक्षते, साक्षात् सम्बन्धः, परम्परासम्बन्धो न, साक्षात् सम्बन्धः अपेक्षते। तदा एव अन्तःकरणवृत्तिरूपं ज्ञानं जायते, प्रमाणेन तदा एव जायते। अतएव सर्वमपि ज्ञानम् अन्तःकरणवृत्तिरूपं जायमानं ज्ञानम्। अस्तु, मनसः किमर्थं तावद्दूरं गमनम् अपेक्ष्यते इत्युक्ते अतएव कदाचित् एवं भवति, चक्षुस्सन्निकृष्टेऽपि विषये मनस्सन्निकर्षो नास्ति इति कृत्वा ज्ञानं न जातम् इति सम्भाव्यते। यथा महापथे गच्छन् वर्तते कश्चित्, पुरतः केचन जनाः आगताः, अयम् एवं सर्वमपि मार्गं पश्यन्नेव गच्छति, तर्हि पुरतः यः आगतः तमपि अवश्यं सः पश्येत्, नाम तेन सह चक्षुसन्निकर्षः अवर्जनीयः वर्तते। परन्तु पश्चात् सः वदति अहम् एनं न दृष्टवान् इति। न दृष्टवान् इति कथं? चक्षुसन्निकर्षे सति तद्विषयकं ज्ञानं कुतो न जातं? तदा तत्र उत्तरम् उच्यते, अन्यत्र मना अभूवं नादर्शम् इति। बृहदारण्यकश्रुत्या इदं प्रदर्श्यते। अन्यत्र मना अभूवं नाश्रौषम्। शब्दविषये तु इतोपि सम्यक् वक्तुं शक्यते। प्रवचनं प्रचलति, श्रोतारः तत्रैव उपविष्टाः सन्ति, तेषां श्रोत्रपथं प्राप्नोत्येव वीचितरङ्गन्यायेन। श्रोत्रपथं प्राप्नोति, तथापि कश्चित् शब्दः न श्रुतो भवति। तत्र किं कारणम् इत्युक्ते श्रोत्रसन्निकर्षो न जातः इति न, श्रोत्रसन्निकर्षः शब्दस्य विषयस्य जातः, परन्तु मनस्सन्निकर्षः न जातः। कुतो न जातः इत्युक्ते प्रतिबन्धकवशात्। प्रतिबन्धकादृष्टं किमपि वा स्यात्, अन्यत्र मना अभूवं नाश्रौषमिति इत्येवं श्रुतिः प्रदर्शयति। तथा च एतच्छ्रुत्यनुसारेण वेदान्तिभिः प्रक्रिया कल्पिता। यथा इन्द्रियस्य विषयेण सह सम्पर्कः अपेक्षते, तथा अन्तःकरणस्यापि विषयेण सह सम्पर्कः अपेक्षते, तदा एव विषयस्य प्रत्यक्षात्मकं ज्ञानं भवति इति। एतच्च अयं विषयः अत्र नूतनः, वेदान्तिप्रक्रियायाम् एव वर्तते, अन्यत्र नास्ति। तदनन्तरम् एकः विशेषः कः इत्युक्ते, यद् ज्ञानं जायते एतादृशरीत्या प्रत्यक्षात्मकम्, इदं तु सन्निकर्षवशात् जायते चेत् प्रत्यक्षात्मकं, व्याप्तिज्ञानवशात् जायते चेत् अनुमित्यात्मकं, सा प्रक्रिया तु सर्वत्र समाना वर्तते। अन्तःकरणवृत्तिरूपं ज्ञानं जायते इति अयं विशेषः वेदान्तिप्रक्रियायाम्। तज्ज्ञानं कथम् अस्माभिः ज्ञायते, तस्य स्वप्रकाशता वा अनुमेयता वा इत्युक्ते वेदान्तिनां मते नित्यं ज्ञानम् एकं यत् स्वीकृतमस्ति तत् साक्षिरूपं, तदेव साक्षी। नाम जायमानं यत् वृत्तिरूपं ज्ञानमस्ति तत् ज्ञानं साक्षिणा व्याप्तमेव उत्पद्यते इति कृत्वा ज्ञायमानमेव स्वयं तज्ज्ञानं ज्ञायमानमेव उत्पद्यते, नाम प्रकाशमानमेव सत्ता वर्ते। तावत्पर्यन्तं
ज्ञानं साक्षिणा भास्यते एव, भासमानमेव भवति, अभासमानं ज्ञानं न भवति। अस्मिन् पक्षे प्राभाकरवत् ज्ञानस्य स्वप्रकाशत्वं, जायमानज्ञानस्य स्वप्रकाशत्वं न स्वीकृतं, भाट्टमते इव अनुमेयत्वमपि न स्वीकृतं, किन्तु प्राभाकरमते यथा स्वप्रकाशत्वस्वीकारेण यादृशं फलं भवति तत् फलं लभ्यते। नाम क्षणविलम्बं विना ज्ञानं, स्थितं ज्ञानं, जायमानं ज्ञानम् अस्माभिः ज्ञायते एव। अस्माभिरज्ञायमानं किञ्चित् ज्ञानम् अस्माकं नैव जायते इति स्थितिः। एवञ्च यः ज्ञानस्य आश्रयः इति तैः उक्तं प्राभाकरैः आत्मा, सः आत्मा नित्यज्ञानस्वरूपः वेदान्तमते। तर्हि नित्यज्ञानस्वरूपस्य चैतन्यं वृत्तिरूपे ज्ञाने व्याप्तमेव वर्तते। एकः दृष्टान्तः उच्यते वार्तिककारैः। कुलालः यदा घटं सम्पादयति तदा घटस्य अन्तः कश्चन अवकाशः, जलपूरणार्थम् अवकाशस्तु तेन सम्पाद्यते एव। तादृश अवकाशं विना तु सः घटः न भवति। यथा जलाहरणरूपप्रयोजनार्थं घटः निर्मीयते। घटः यस्मिन् क्षणे उत्पद्यते तस्मिन् क्षणे तत्र घटस्य अन्तः आकाशः अस्ति न वा? अस्ति इत्येव वक्तव्यं। रूपरसादिकं तु घटोत्पत्त्यनन्तरं अग्रिमक्षणे तत्र जायते इति नैयायिकाः वदन्ति। तत् कामं भवतु, तत् सः सिद्धान्तः सर्वानुमतः नास्ति, सर्वदार्शनिक अनुमतः नास्ति, परन्तु तैः स्वीक्रियते भवतु। परन्तु घटः यस्मिन् क्षणे उत्पद्यते तस्मिन् क्षणे आकाशः तत्र अस्ति न वा? एवं न वक्तुं शक्यते घटः उत्पन्नः निराकाशः अनन्तरं तत्र द्वितीयक्षणे आकाशः प्रविष्टः। इयं प्रक्रिया तु नैयायिकानामपि न सम्मता अस्ति। अतः घटस्य प्रथमक्षणे प्रभृति अन्तराकाशः वर्तते एव यथा, एवञ्च घटः आकाशेन अन्तः व्याप्तः एव उत्पद्यते, न तु उत्पद्य अनन्तरं व्याप्तो भवति आकाशेन। तद्वत् अंतःकरणस्य याः वृत्तयः सन्ति, वृत्तिरूपाः परिणामाः ये भवन्ति, ते आत्मचैतन्येन व्याप्ताः एव उत्पद्यन्ते। अतः प्रकाशमाना एव भवन्ति, न कदाचित् अप्रकाशमानाः तिष्ठन्ति। तथा च ज्ञानस्य विद्यमानतादशायाम् अवश्यं प्रकाशमानत्वम् इति अयमपि नियमः अस्ति। अतः अनुव्यवसायवादः एभिः वेदान्तिभिरपि नाङ्गीक्रियते। यथा तार्किकाणाम् अनुव्यवसायवादः अस्ति तथा एतेषां नास्ति। तस्मात् ज्ञानविषये एवं रीत्या ज्ञानस्वरूपविषये भेदाः सन्ति। इतः परम् इदं यद् ज्ञानम् इति उच्यते तत् सविकल्पकं निर्विकल्पकम् इति भेदः अस्ति। सविकल्पकं निर्विकल्पकम् इत्यत्र येभिः व्यवहारस्तु क्रियते सविकल्पक निर्विकल्पक भेदेन, परन्तु तार्किकैः यत् निर्विकल्पकम् उच्यते तदत्र नोच्यते इति अस्माभिः अवगन्तुं शक्यते। तार्किकाणां निर्विकल्पकं ज्ञानम् अत्यन्तम् अतीन्द्रियं भवति। तत् सर्वथा अनुमेयं, कस्यापि अनुभवयोग्यं नास्ति, केनापि न प्रत्यक्षम् अनुभूयते निर्विकल्पकं ज्ञानं तार्किकमते। परन्तु अत्र तथा नास्ति। निर्विकल्पकम् इति यद् ज्ञानमुच्यते तत् निष्प्रकारकं ज्ञानं। निष्प्रकारकम् इति वा भवतु, विशेषधर्म अप्रकारकम् इति वा भवतु, द्वेधा अत्र दृश्यते। धर्मविशेषः यत्र न ज्ञायते, इदं किमपि अस्ति इति प्रथमतः ज्ञानं जायते, अनन्तरं समीपगमने श्री ओ इदं तु रजतं वर्तते इति विशेषधर्मप्रकारकं ज्ञानं जायते। अत्र कौमारिलाः किं वदन्ति, पूर्वं यद् ज्ञानं जातं धर्मविशेषः तत्र न प्रकारतया भातः, तद् ज्ञानं निर्विकल्पकं। तदपेक्ष्य पश्चात् धर्मविशेषेण स्पष्टतया यद् ज्ञानं जातं तद् भवति सविकल्पकम् इति। एवञ्च निर्विकल्पक सविकल्पकयोः स्वरूपे एव सिद्धान्तभेदः अत्र दृश्यते। परन्तु सर्वमपि ज्ञानं भाट्टमते अतीन्द्रियमेव, परन्तु वेदान्तिमते सविकल्पकं निर्विकल्पकं च सर्वमपि ज्ञानं साक्षिभाष्यं वृत्तिरूपम् इति कृत्वा वृत्तिरूपं ज्ञानम् अत्र अतीन्द्रियं ज्ञानं वेदान्तिमते नाङ्गीक्रियते एव। इदानीं मम समयः प्रायः समाप्तः। एतावता
मया ज्ञानोत्पत्तिविषये एतेषां दार्शनिकानां बहवः मतभेदाः सन्ति। तत्र केचन विचाराः विदुषां पुरतः उपस्थापिताः यथामति। अत्र एतावदेव उक्त्वा अहम् इदं भाषणम् उपसंहरामि।